अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम्। यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तदितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रियः कान्तो अनन्तो वरगुणगणैकास्पदवपूहताशेषावद्यः परमखपदो वाङ्मनसयोः अभूमिर्भूमिर्यो नतजनदृशामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे। प्रणम्य शिरसाचार्यंस्तदादिष्टेन वर्त्मना ब्रह्मसूत्रपदान्तस्थवेदान्तार्थः प्रकाश्यते। श्रीमद्वेदान्तदीपे द्वितीयाध्यायस्य अविरोधाध्यायस्य प्रथमपादस्य स्मृतिपादस्य प्रथमम् अधिकरणं स्मृत्यधिकरणम्। स्मृत्यनवकाशदोषप्रसंग इति चेन्नान्यस्मृत्यनवकाशदोषप्रसंगात् इतरेषाञ्चानुपलब्धेः इति सूत्रद्वयात्मकम् इदम् अधिकरणम्। अविरोधाध्यायः अतः विरोधाभावः प्रदर्श्यते। नाम जगत्कारणवादि वेदान्तवाक्यानि यानि वर्तन्ते तेषां कृते यो यो विरोधः समायाति तत्तादृशविरोधानां परिहारः अत्र प्रकाश्यते। कपिलस्मृतिविरोधः सर्वप्रथमः। अतः स्मृतिविरोधशङ्का एवञ्च तस्य परिहारः। कपिलस्मृतिः तस्य विरोधशङ्का तत्परिहारः। तदादौ अस्य अधिकरणस्य पारायणं स्मृत्यनवकाशदोषप्रसंग इति चेन्नान्यस्मृत्यनवकाशदोषप्रसंगात् वेदान्तानां समस्तचिदचिद्विलक्षणा स्पृष्टहेयगन्धसर्वज्ञताद्यनन्तकल्याणगुणगण गुणाकारब्रह्मैकपरत्वं प्रतिपादितं कापिलादिस्मृतिविरोधेन चालयितुं शक्यम् उत न इति संशयः। शक्यमिति पूर्वः पक्षः। श्रुतिविरुद्धायाः स्मृतेः अनादरणीयत्वे स्थितेपि वेदान्तवेद्यार्थस्य दुर्ग्रहत्वेन अल्पश्रुतैः मन्दमतिभिः आप्तप्रणीतस्मृत्युपबृंहणेन विना तेषां निश्चयः नोपपद्यते। कपिलस्मृतिः केवलतत्त्वपरा इति तथैव हि उपबृंहणन्याय्यम्। अन्यथा आप्तप्रणीतायाः केवलतत्त्वपरायाः तस्याः अनवकाशप्रसङ्गः इति वेदान्तवेद्यं जगत्कारणं प्रधानम्। राद्धान्तस्तु वेदान्तस्य उपबृंहणापेक्षत्वेपि आप्ततममन्वादिस्मृतिभिः वेदान्ताविरोधिनीभिः एव उपबृंहणन्याय्यम्। अन्यथा तासां बह्वीनाम् अनवकाशप्रसङ्गः महानयन् दोषः स्यात्। न च तासां धर्मप्रतिपादनांशोपबृंहणत्वेन सावकाशत्वम्। यतः
धर्माणामपि स्वरूपं परब्रह्मभूतपरमपुरुषाराधनत्वं इष्टापूर्तं बहुधा जातं जायमानं विश्वं बिभर्ति भुवनस्य नाभिः तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदुचन्द्रमाः यज्ञैस्त्वमिज्यसे नित्यं सर्वदेवमयाच्युता इत्यादि श्रुतिस्मृतिभिः सूत्रमपि व्याख्यातम्। अतीन्द्रियार्थ साक्षात्कार समर्थस्य कपिलस्य वेदान्तानां परब्रह्मपरत्व अनुपलब्धेः प्रधानपरत्वमेव आश्रयणीयम् इत्यत उत्तरं पठति। इतरेषाञ्चानुपलब्धेः इतरेषां मन्वादीनां वेदविदग्रेसराणां सर्वातीन्द्रियार्थसाक्षात्कारसमर्थानां प्रधानपरत्व अनुपलब्धेः ब्रह्मपरत्वोपलब्धेश्च ब्रह्मपरत्वमेव आश्रयणीयम्। वेदान्तप्रतिपन्नार्थविरुद्धायास्तु कपिलोपलब्धेः भ्रान्तिमूलत्वं कल्पयितव्यम् इति स्मृत्यधिकरणम्। वेदान्तः एवञ्च वेदान्ते कारणत्ववचनं जगत्कारणत्वम् उपपादयति। जगत्कारणत्वं परमपुरुषस्य वक्ति। यदि जगत्कारणत्वं परमपुरुषस्य वेदान्तः उपपादयति, परन्तु स्मृतिः प्रधानकारणत्वं वक्ति, तत्रापि कापिलस्मृतिः। कापिलस्मृतिः इति चेत् कपिलप्रवर्तिता स्मृतिः। कपिलः ऋषिं प्रसूतं कपिलम् इत्येवं रूपेण प्रसिद्धः। ऋषीणां मध्ये एव सर्वादिमः उद्गमस्थानरूपेण विद्यमानः। नाम ऋषिपरम्परायाः एव सर्वादिमः ऋषिः कपिलस्मृतिः। कपिलादेव ऋषिप्रसूतिः ऋषिपरम्परा इत्याकारिका समारब्धा भवति। तत्तादृशः कपिलः अयं कपिलः साक्षात् भगवान् एव भगवदवताररूपेणापि उच्यते। तस्य स्मृतिः कपिलस्मृतिः। वेदः वेदस्य अर्थः कथम् उपपादनीयः इत्येवं रूपेण विचारः आयाति चेत् स्मृतीतिहासपुराण उपबृंहणेनैव श्रुत्यर्थः कल्पनीयः इत्युच्यते। अत एव वदन्ति अपि येषां कृते श्रुतीतिहासपुराणादीनां परिज्ञानं न भवति ते श्रुत्यर्थं सम्यक् पर्यालोचयितुं नार्हन्ति। अतः श्रुत्यर्थस्य विस्तारः उपबृंहणाधारेण स्मृतीतिहासपुराणाद्याधारेण कार्यः। स्मृतीतिहासपुराणादिः इत्युच्यते तत्र स्मृतिः प्रथमा। तत्रापि कापिलस्मृतिः ऋषिपरम्परायाः एव आदिमरूपेण विद्यमानेन कपिलेन प्रवर्तिता स्मृतिः कापिलस्मृतिः। तत् कापिलस्मृतौ प्रधानस्यैव कारणत्वम् उपपाद्यते। अतः तदनुगुणत्वेनैव खलु श्रुत्यर्थः विस्तारणीयः। तदनुगुणत्वेन रूपेण यदि विस्तारः न क्रियते, पूर्वतन अध्याये स्पष्टरूपेण उक्तं
प्रधानस्य कारणत्वं न भवति अपि तु परमपुरुषस्यैव इति। यदि परमपुरुषस्यैव कारणत्वं प्रधानस्य कारणत्वं नास्ति तर्हि स्मृतेः प्रधानस्मृतेः कापिलस्मृतेः अनवकाशदोषप्रसङ्गः निरर्थकत्वापत्तिः। तस्याः स्मृतेः कपिलस्मृतेः श्रुत्यर्थपर्यालोचनायां प्रमाणरूपेण अवकाशः नास्ति इति खलु भवति। अतः आदावेव वदति कापिलस्मृतेः श्रुत्यनवकाशदोषप्रसङ्गः खलु इति। तदेव पूर्वपक्षिणाम् आक्षेपोऽपि। अतः स्पष्टरूपेण आदौ उपपादयन्ति वेदान्तानां समस्तचिदचिद्विलक्षण अस्पृष्ट हेयगन्ध सर्वज्ञताद्यनन्तकल्याणगुणाकार ब्रह्मैकपरत्वं प्रतिपादितम्। वेदान्तः ब्रह्मैकपरम् ब्रह्म तत्त्वम् एकमेव उपपादयति कारणत्वेन रूपेण। कीदृशं ब्रह्म? अनन्तकल्याणगुणाकरं ब्रह्म ब्रह्मैकमेव जगत्कारणपरम् इत्येवं रूपेण उपपादयति। तद्ब्रह्म सर्वज्ञतादि अनन्तकल्याणगुणाकरं न केवलं तावदेव हेयप्रत्यनीकञ्च तदेव वक्ति। हेयगन्ध अस्पृष्टहेयगन्ध हेयगन्धस्यापि स्पर्शो नास्ति। नाम अखिल हेयप्रत्यनीकं समस्तकल्याणगुणाकरं परं ब्रह्म एव वेदान्तः प्रतिपादयति। सच्च परं ब्रह्म समस्तचिदचिद्विलक्षणम् इत्येवं रूपेण अपि उपपादयति। एवञ्च अहं न ब्रह्म प्रधानं ब्रह्म न भवति प्रकृतिः ब्रह्मण प्रकृत्यपेक्षयापि विलक्षणम् अहं जीवः जीवापेक्षयापि सर्वथा विलक्षणं समस्तकल्याणगुणाकरं हेयप्रत्यनीकं परं ब्रह्म एव जगत्कारणत्वेन रूपेण वेदान्तः उपपादयति इति पूर्वतन अध्याये प्रथमाध्याये स्पष्टरूपेण प्रतिपादितम्। तदानीं कापिलादिस्मृतिविरोधः भवति। तादृशविरोधेन चालयितुं शक्यम् उत न? तद्विरोधेनैव वेदान्तार्थः एतादृशः इति उपपादयितुं शक्यते उत न इति प्रश्नः संशयः। कापिलादिस्मृतिविरोधेनैव चालयितुं शक्यम् इति पूर्वः पक्षः, न शक्यम् इत्येवं रूपेण सिद्धान्तः। पश्यन्तु, शक्यमिति पूर्वः पक्षः श्रुतिविरुद्धायाः स्मृतेः अनादरणीयत्वे स्थितेपि वेदान्तवेद्यार्थस्य दुर्ग्रहत्वेन अल्पमतिभिः मन्दमतिभिः आप्तप्रणीत स्मृत्युपबृंहणेन विना तेषां निश्चयः नोपपद्यते। कापिलादिस्मृतिविरोधेन चालयितुं शक्यम्। श्रुतिविरुद्ध स्मृतिः श्रुतौ तु ब्रह्मकारणमित्युपपाद्यते, स्मृतौ तु प्रधानकारणत्वं प्रतिपाद्यते। तदानीं स्मृतिः अनादरणीया भवति। तदानीं वेदान्तात् वेद्यस्य अर्थस्य दुर्ग्रहत्वेन वेदान्तोदितः अर्थः सः न हि ग्रहीतुं शक्यः कैः? मन्दमतिभिः। अतः
स्मृतेः अवलम्बनं कर्तव्यम् उपब्रह्मणरूपेण। आप्तप्रणीतस्मृत्यु उपब्रह्मणेन विना। स्मृतिः आप्तप्रणीता, आप्ताः ऋषयः। कः आप्तः इति चेत् यस्य वाक्ये अप्रामाणिकता एव न भवति सः आप्तः। ऋषिः आप्तः, सः वक्ति। तत्रापि कपिलस्मृतिः। कपिलस्तु आप्ततमः, यतोहि ऋषीणामेव प्रसूतिस्थानं सः सर्वादिमः। अतः वदति मन्दमतिभिः आप्तप्रमणीतसुस्मृत्युपब्रह्मणेन विना तेषां निश्चयः, नाम वेदान्तवाक्यानां निश्चयः नोपपद्यते। कपिलस्मृतिः केवल तत्वपरा इति तथैव हि उपब्रह्मणं न्याय्यम्। कपिलस्मृतिः केवल तत्वपरा इति तथैव कपिलस्मृतिस्तु केवलं तत्वमेव उपपादयति, नाम 25 तत्वम्। प्रकृतिः, पुरुषः, पंचभूतानि, पंचेन्द्रियाणि, एतेषामेव उपपादनं करोति। तत्वपरा इति चेत् तत्वपरत्वेन रूपेण विद्यमाना सा स्मृतिः सर्वप्रधाना भवति। अतः यदि तस्य अनादरः क्रियते, आप्तप्रणीतायाः केवलतत्वपरायाः तस्याः। पश्यन्तु, अन्याः याः स्मृतयः वर्तन्ते तासु स्मृतिषु आचार अनुष्ठादिकम्, अन्यान्य धर्मशास्त्रविचारादिकम्, अन्यान्य संबंधादिकम्, आशौचादिकम्, जन्माशौचादिकम्, मरणाशौचादिकं सर्वम् उपपादयति। परन्तु कपिलस्मृतिः, सांख्यस्मृतिः केवलं तत्वमेव उपपादयति, आचारादिकं न उपपादयति। अतः केवल तत्वपरा एषा कपिलस्मृतिः अन्यस्मृतीनामपेक्षयापि अत्यन्तम् उत्कृष्टा। इदानीं कपिलस्मृतेः प्राधान्यम् औत्कृष्ट्यं द्विधा उक्तम्। एकं कपिलः ऋषिपरम्परायाः एव आदिमः, ऋषिं प्रसूतं कपिलम् इत्येवं रूपेण प्रसिद्धः। अतः तत्कृतस्मृतेः अनादरणं न योग्यम्। द्वितीयं कपिलस्मृतौ केवलं तत्वोपदेशः एव भवति, अतः अपि तत्प्रधानं मुख्यम्। तत्तादृशायाः केवलतत्वपरायाः तस्याः स्मृतेः इदानीम् अनवकाशत्वप्रसङ्गः कुतः? वेदान्तवेद्यं परं ब्रह्म जगत्कारणत्वेन रूपेणैव उपपादयति वेदान्तेषु। अत्र तु प्रकृतेः उपपादनं करोति। तर्हि उपब्रह्मणरूपेण स्मृतेः ग्रहणमेव नाभूत् खलु। अतः कपिलस्मृतेः अनवकाशदोषप्रसङ्गः इति अत एव हेतोः तस्य अनवकाशत्वं न वक्तव्यं चेत् पूर्व अध्याये यत् जगत्कारणत्वं परब्रह्मतत्त्वस्य उक्तं तत् नाङ्गीकर्तव्यं। कथमपि स्मृत्युक्तरीत्या
प्रधानकारणत्वमेव उपपादनीयम्। श्रुतिवाक्ये कुत्रचित् विरोधो भवति चेत् श्रुत्यनुगुणत्व स्मृत्यनुगुणत्वेन रूपेण नाम प्रधानकारणत्व अनुगुणत्वेन रूपेणैव तेषां वाक्यानाम् अन्येषां विरुद्धवाक्यानां व्याख्यानादिकं कर्तव्यम् इति पुनः प्रबले आक्षेपे सति। अतः वेदान्तवाक्यं जगत्कारणं प्रधानमेव इत्येवं रूपेण भवति चेत् राद्धान्तस्तु न वास्तव नान्तरे ಮೊದಲು ಸೊನ್ನೆ ಅಪ್ರಂದನೆ ಏನಕ್ಕೆ ಮೆಸೇಜ್ राद्धान्तस्तु वेदान्तस्य उपब्रह्मणापेक्षत्वेपि सत्यं वेदान्तस्य कृते उपब्रह्मणस्य अपेक्षा वर्तते वेदस्य अन्तभागः परन्तु वेदान्तस्य उपब्रह्मणस्य अपेक्षा वर्तते इति चेत् तदानीम् आप्तत्वम् आप्ततमत्वम् इत्यादिकं कथं निर्धारणीयं तदालोकनीयं खलु। स्मृतयः अपि बह्व्यः वर्तन्ते केवलं कापिला स्मृतिः एव इति न। मनुस्मृतिः याज्ञवल्क्यस्मृतिः अनेकाः स्मृतिग्रन्थाः सूत्रग्रन्थाः सर्वेपि वर्तन्ते। तेषां सर्वेषाम् आधारेणैव अर्थानुसन्धानं कर्तव्यं। तत्रापि प्रामाण्यमपि प्राबल्यमपि स्मृतेः श्रुतेः प्राबल्यम् अनन्तरं स्मृतिः। अतः श्रुत्युक्त अर्थानुगुणत्वेन रूपेण याः याः स्मृतयः अर्थानुसन्धानं कुर्वन्ति उपपादनं कुर्वन्ति ताः स्मृतयः सर्वप्रधानाः भवन्ति। कापिलस्मृतिः आदिमस्मृतिः कपिलः ऋषिप्रसूतरूपेण विद्यमानः। कपिलस्मृतौ केवलं तत्त्वानामेव विचारः वर्तते परन्तु श्रुत्युक्तरूपेण अर्थानुसन्धानं तत्र नास्ति श्रुतिविरुद्धरूपेण अर्थानुसन्धानं वर्तते। एतद्विना अन्याः याः स्मृतयः मन्वादयः वर्तन्ते तासु स्मृतिषु स्मृत्युक्तप्रकारेणैव अर्थानुसन्धानं वर्तते। तदानीम् उपब्रह्मणरूपेण कापिलस्मृतिं विहाय मन्वादिस्मृतयः एव स्वीकार्याः भवन्ति। ताश्च अधिकाः स्मृतयः अनेकाः स्मृतयः एकस्मृतिविरोधस्य दृष्ट्या एकस्मृतिविरोधस्य अनेकस्मृतिविरोधापेक्षया एकस्मृतिविरोधः शक्यः क्लेशो नास्ति क्लेशाय न भवति सह्यः अपि भवति। अतः स्मृतिः श्रुत्यपेक्षया दुर्बला। अतः श्रुत्यर्थस्य विवरणं यत्र भवति तादृशस्मृतीनाम् आधारेणैव अर्थानुसन्धानं कर्तव्यम्। विरुद्धार्थप्रतिपादकस्मृतीनाम् आधारेण अर्थानुसन्धानं न कर्तव्यम्। कपिलस्मृतौ विरुद्धार्थानुसन्धानं वर्तते नाम प्रधानकारणत्ववादः वर्तते। मनुस्मृतौ याज्ञवल्क्यस्मृतौ एवमन्यत्र च सर्वत्रापि ब्रह्मकारणत्ववादः वर्तते। अनवधिकातिशय अखिलहेयप्रत्यनीका समस्तकल्याणगुणाकरस्यैव परब्रह्मतत्त्वस्यैव जगत्कारणत्व उपपादनं बह्वीषु स्मृतिषु उपलभ्यमानत्वात् तासां बह्वीनां स्मृतीनाम् अनवकाशदोषः न भवेत् विरोधः न भवेत्।
अतः एकस्मृतिविरोधः स्वीकार्यः। एवञ्च भवतु कामं कपिलस्मृतेः अनवकाशत्वप्रसङ्गः श्रुतिविरुद्धार्थप्रतिपादनात् ऋषिप्रसूतः इति तस्य प्राधान्यं वर्तते इति कृत्वा तत्तादृशं स्मृतिविरुद्ध अर्थानुसन्धानं तु कर्तुं श्रुतिविरुद्ध अर्थानुसन्धानं तु कथमपि कर्तुं न शक्यते। यदि कपिलस्मृत्यनुगुणत्वेन रूपेणैव श्रुत्यर्थपर्यालोचना क्रियते तदानीं श्रुतेः अपेक्षया स्मृतेः एव परमं प्राधान्यमिति भवति, श्रुतेः प्रामाण्यमपि अपगच्छति। अतः श्रुतिः एव प्रबलप्रमाणरूपा। तत्र यदुक्तं तत्तादृश अर्थानुसन्धानं यत्र वर्तते तादृशस्मृतीनामेव अवलम्बनं कृत्वा उपब्रह्मणरूपेण उपादाय श्रुत्यर्थविस्तारः कार्यः। अतः एकस्याः कापिलस्मृतेः अनवकाशविरोधः स्वीकार्यः। अतः वदति वेदान्तस्य उपब्रह्मणापेक्षत्वेपि उपब्रह्मणस्य अपेक्षा वर्तते वेदान्तस्य कृते, परन्तु मन्वादिस्मृतिभिः वेदान्त अविरोधिनीभिः एव उपब्रह्मणं न्याय्यम्। वेदान्त अविरोधिनी स्मृतयः मन्वादिस्मृतयः तासां स्मृतीनाम् अवलम्बनेनैव श्रुत्यर्थविस्तारः न्याय्यः। अन्यथा तासां बह्वीनां स्मृतीनां मनुयाज्ञवल्क्यादिस्मृतीनां बह्वीनाम् अनवकाशप्रसङ्गः स्यात्। सः महान् दोषः, एष तु लघुदोषः। एकस्मृतिविरोधार्थं बहुस्मृतिविरोधः न स्वीकार्यः। न च तासां धर्मप्रतिपादनांशोपब्रह्मणत्वेन सावकाशत्वं। पश्यन्तु, तत्र आचारादिकं प्रतिपादितं, धर्मप्रतिपादनं कृतम्, अतः तेषां सावकाशत्वं नास्ति इति न वक्तव्यं। धर्मप्रतिपादनं करोति चेदपि श्रुतिविरुद्धरूपेण धर्मप्रतिपादनं न करोति खलु। श्रुतौ यत् वर्णाश्रमधर्मादिकम् उपपादितं तत्तादृशमेव वर्णाश्रमधर्मादिकम् अत्रापि उपपाद्यते, आचारादिकम् उपपाद्यते, तदनुगुणत्वेन रूपेणैव। भवतु कामं तत्त्वपर्यालोचना अधिकरूपेण न स्यात्, परन्तु ब्रह्मतत्त्वस्य कारणत्वपर्यालोचना तु अस्त्येव। प्रधानस्य जगत्कारणत्वपर्यालोचना नास्त्येव। अतः श्रुत्यनुगुणत्वेन रूपेण विद्यमानत्वात् एतदेव अङ्गीकर्तव्यं। यतः धर्माणामपि स्वरूपं परब्रह्मभूत परमपुरुष आराधनत्वं। तत्र धर्मप्रतिपादनमस्ति मन्वादिस्मृतिषु। यज्ञयागादिपरिकल्पनं वर्तते, नित्यनैमित्तिकप्रायश्चित्तादिविषयकं वर्तते, नित्याराधनादिकं कथं कर्तव्यम्, आश्रमधर्मादिकं कथं परिपालनीयमिति वर्तते। तत्सर्वमपि भगवदाराधनरूपमेव। अस्मत्कृते तु पूर्वकाण्डे उपपादितं यज्ञयागादिकमपि भगवदाराधनरूपमेव। एवञ्चेत् धर्मादिकं विरुद्धं तु न भवति। अतः स्पष्टयति धर्माणामपि परब्रह्मभूत परमपुरुष आराधनत्वं। कुत्र प्रोक्तम्? इष्टापूर्तं बहुधा जातं जायमानं विश्वं बिभर्ति भुवनस्य नाभिः। परमपुरुषः परमात्मा सम्पूर्णस्य अण्डकोटिब्रह्माण्डस्य कृते नाभिरूपेण स्थितः सन् सर्वेषां कृते यद्यज्जायमानं भवति तस्य सर्वस्य कृते इष्टम् आपूर्तं सर्वमपि अनुगृह्णाति। कश्चित् इष्टम् इच्छति तत्कृते तदनुगृह्णाति, कश्चित् आपूर्तम् इच्छति तत्कृते तदनुगृह्णाति।
तत्सर्वं कुर्वन्नेव एषः इष्टापूर्तादिकं कुर्वन्नेव इष्टं यागादि पूर्तं खातादि नाम कुण्डपरिकल्पनादिकं परोपकारार्थं क्रियमाणं यद्भवति तत्सर्वं यज्ञयागादिकम् इष्टं तत्सर्वं परमपुरुषः एव अनुगृह्णाति अस्मत्कृते एव अनुगृह्णाति अनुगृह्णन् जगतः नाभिस्थाने नाम मुख्यस्थाने विद्यमानः सन् अनुग्रहं करोति अत एव वदति इष्टापूर्तादिकम् अग्निवायुवादयः खलु करोति इति चेत् अग्निवायुवादयः अपि एष एव अग्नेः उपासनं करोमि अग्निः मत्कृते सुखमनुगृह्णाति अग्नेः उपासनमिति चेत् अग्निरूपेण विद्यमानस्य परमात्मनः एव उपासनम् अतः अग्नि अन्तर्यामिरूपेण विद्यमानः सः परमात्मा एव मत्कृते अनुगृह्णाति फलम् अग्निद्वारा इन्द्रस्य आराधनं करोमि अग्निद्वारा वायोः आराधनं करोमि अग्निद्वारा अन्यस्य कस्यापि यमादीनामपि करोमि परन्तु तत्तत् अन्तर्यामि भूत्वा परमपुरुष एव न मत्कृते अस्माकं फलादिकम् अनुगृह्णाति अतः अग्निवायुवादयः पृथग्भूताः एते न तदेव अग्निः तद्वायुः तत्सूर्यः तदु चन्द्रमाः तद् उ इति चेत् एव तदेव चन्द्रमाः तदेव सूर्यः तदेव वायुः तदेव इति चेत् परं ब्रह्मैव परमपुरुषः एव अग्निवायुवादित्यादिरूपेण विद्यमानः सन् अस्मत्कृते इष्टादिकं स्वर्गादिकम् अन्यत् किमपि फलादिकम् अपेक्षितं निखिलम् अनुगृह्णाति अतः परब्रह्मैव यज्ञयागादिकं धर्मादिकं परमपुरुषस्यैव आराधना अन्यत् किमपि नास्ति यज्ञैस्त्वमिज्यसे नित्यं सर्वदेवमयाच्युता इति विष्णुपुराणं हे सर्वदेवमया सर्वदेवस्वरूप त्वं यज्ञैः युज्यसे नित्यं युज्यसे अग्नये स्वाहा कृत्तिकाभ्य स्वाहा वायवे स्वाहा इंद्राय स्वाहा सूर्याय स्वाहा चंद्रमसे स्वाहा पित्रे स्वाहा पित्रे स्वधा इत्यादिना बहुरूपेण अपि त्वमेव युज्यसे तवैव आराधनम् अतः धर्मः आचारः अनुष्ठानं यज्ञयागादिकं नित्यनैमित्तिकादिकं यत् आचार धर्मादिकं श्रुतस्मृतौ मन्वादिषु उपपादितं तत्सर्वमपि भगवदाराधनरूपमेव अतः विरोधो नास्ति अतः तासां स्मृतीनां भगवदाराधनरूपेण धर्मादिप्रतिपादकानां मन्वादिस्मृतीनां बह्वीनाम् अनवकाशत्वदोषः भवति अप्रमाणत्वदोषः भवति यदि कापिलस्मृतिम् एकम् उपादाय प्रकृतिकारणत्वम् उपपादयामः तर्हि बह्वीनां स्मृतीनाम् अनवकाशत्वप्रसङ्गः भवति अतः तत्तादृश बहुश्रुतिविरोध अपेक्षया एकश्रुतिविरोधः शक्यः एकस्मृतिविरोधः शक्यः ग्राह्यः तदपि श्रुतिविरुद्धप्रकृतिकारणत्वं वक्ति अतः कपिलस्मृतिः अस्मत्कृते प्रमाणरूपेण न भवति कापिलं सांख्यं कथमपि प्रमाणं न भवति तत् परित्यक्तव्यमेव अतः स्पष्टयति इति सूत्रमपि व्याख्यातम् अतीन्द्रियार्थसाक्षात्कारसमर्थस्य कपिलस्य एतेन योग अतीन्द्रियार्थसाक्षात्कारसमर्थस्य कपिलस्य
वेदान्तानां परब्रह्मपरत्व अनुपलब्धेः प्रधानपरत्वमेव आश्रयणीयम् इत्यत उत्तरं पठति। पश्यतु, कपिलः ऋषिः क्रान्तदर्शी। क्रान्तदर्शी इति चेत् अतीन्द्रियस्यापि अर्थस्य स्वीय योगमहिम्ना साक्षात्कारं कर्तुं प्रभवति, स एव ऋषिः भवितुमर्हति। तो अतीन्द्रियार्थदर्शी कपिलस्य वाक्यस्य स्मृतेः अप्रमाणत्वं कथं शक्यते, अप्रामाणिकत्वं कथं शक्यते? अतः वेदान्तानामपि परब्रह्मपरत्वं न प्रधानपरत्वमेव आश्रयणीयं। नाम कपिलस्मृत्युक्त अर्थानुसन्धानम् अनुसृत्यैव वेदान्तवाक्यानामपि अर्थानुसन्धानं कर्तव्यं। नाम प्रकृतिकारणत्ववाद अनुगुणत्वेन रूपेणैव वेदान्तवाक्यानां चिन्तनं कर्तव्यम् इति पुनरपि प्रबले आक्षेपे आगते सति वक्ति, यदि कपिलस्मृत्यनुगुणत्वेन रूपेण वेदान्तवाक्यार्थानुसन्धानं क्रियते तर्हि इतरेषां स्मृतीनाम् अनुपलब्धिः भवति, अप्रामाणिकत्वं भवति। इतरेषाञ्च अनुपलब्धिः, इतरेषां मन्वादिस्मृतयः कीदृशाः? वेदविदग्रेसराः। एते सर्वेपि मन्वादयः वेदविदग्रेसराः। यथा कपिलः तदपेक्षयापि उत्कृष्टः मनुः। पूर्णरूपेण मनुप्रवर्तितमेव एतत् मानवसमुदायस्य पूर्णरूपेण आदिकारणरूपेण विद्यमानः मानवः एव मनुप्रवर्तितः। साक्षात् श्रीरामचन्द्रस्य वंशे समायाति मनुः, तत्तादृशः अयं मनुः। सः वेदविदग्रेसरः। एवञ्च एतेपि अतीन्द्रियार्थसाक्षात्कारसमर्थाः। यथा कपिलः ऋषिः अतीन्द्रियार्थसाक्षात्कारी, तथा इमे अपि कपिलः, मनुः, याज्ञवल्क्यः इत्यादयः, गौतमः इत्यादयः अपि अतीन्द्रियार्थसाक्षात्कारसमर्थाः। परन्तु प्रधानपरत्वं ते न वदन्ति, प्रधानकारणत्वं न वदन्ति। प्रधानस्य केवलं सहयोगित्वमेव वदन्ति। प्रधानमपि परमपुरुषकारणम् इत्येव उपपादयन्ति। अतः प्रधानपरत्व अनुपलब्धेः ब्रह्मपरत्व उपलब्धेश्च एतेषां ग्रन्थे, एतेषां स्मृतिग्रन्थे वाक्येषु ब्रह्मपरत्व उपपाद्यते, प्रधानपरत्वं नोपपाद्यते। अतः श्रुतौ यदुक्तं ब्रह्मकारणत्वं तदनुगुणत्वेन रूपेण याज्ञवल्क्य मनु गौतमादिस्मृतिषु स्पष्टरूपेण उपपादनात् तदनुगुणत्वेन रूपेणैव अर्थानुसन्धानं कर्तव्यम्। अतः ब्रह्मपरत्वमेव आश्रयणीयं। वेदान्तप्रतिपन्नार्थविरुद्धायास्तु वेदान्ते यत् उदितं ब्रह्मकारणत्वं तद्विरुद्धार्थः एव उच्यते कपिलस्मृतौ। किमिति? प्रकृतिकारणत्वमिति। अतः विरुद्धायाः कपिलोपलब्धेः भ्रान्तिमूलत्वमेव कल्पनीयम्। अनेन कपिलेन यद्यपि ऋषिप्रसूतः अयं कपिलः, तथापि तत्तादृशेन अनेन कपिलेन भ्रान्तिमूलक प्रकृतिकारणत्वमेव उपपादितम्। अतः तदनुगुणत्वेन रूपेण स्मृत्यनुसन्धानं न कर्तुं शक्यते, श्रुत्यर्थानुसन्धानं कर्तुं न शक्यते, वेदान्तार्थविचारः कर्तुं न शक्यते। अतः तस्यैव अनादरः कार्यः। नाम कपिलस्मृत्यनादरः एव योग्यः इत्यर्थः। न केवलं कपिलस्मृतिः,
योगस्मृतेः अपि एतादृशी एव स्थितिः। कुतः? एतेन योगः प्रत्युक्तः, एतेन कपिलस्मृति तिरस्कारेणैव, नाम कपिलस्मृतेः अनादरप्रदर्शनादेव योगस्मृतेः अपि अनादरः कार्यः। तद्वक्त्य एतेन योगः अपि प्रत्युक्तः वेदान्तविरोधित्वात् योगतन्त्रस्यापि जगत्कारणत्वे प्रामाण्यनिरासः। किमर्थं? योगे तु ईश्वरः अङ्गीक्रियते खलु इति चेत् उपपादयति। न्याय्यम् इति हि पूर्वः पक्षः कृत्स्नवेदप्रवर्तनाधिकृतहिरण्यगर्भप्रणीतत्वाद् योगस्य ईश्वरसद्भावाभ्युपगमाच्च अतः योगस्मृत्युपबृंहितत्वेन वेदान्तानाम् अब्रह्मात्मकप्रधानोपराधानप्रतिपादनपरत्वं प्राद्धान्तस्तु कपिलस्मृतिवत् वेदविरुद्धत्वाविशेषात् अनादरणीयैव योगस्मृतिः हिरण्यगर्भस्यापि क्षेत्रज्ञत्वेन भ्रमसम्भवात् योगस्मृतेरपि भ्रान्तिमूलकत्वं सूत्रमपि व्याख्यातम्। पश्यन्तु, योगस्मृतेः कपिलस्मृतेः भवतु योगस्मृत्यनुगुणत्वेन रूपेण अर्थानुसन्धानं कर्तुं शक्यते खलु इति चेत् अन्यनिमिषम् चेत् योगस्मृतिः हिरण्यगर्भेण प्रवर्तितः। हिरण्यगर्भप्रवर्तितत्वात् योगे ईश्वरः अङ्गीक्रियते। कपिलाः साङ्ख्याः ते प्रकृतिकारणवादिनः पुरुषं वदन्ति, परन्तु महापुरुषं नाङ्गीकुर्वन्ति, परमपुरुषं नाङ्गीकुर्वन्ति। एते योगशास्त्रविदः ईश्वरम् अङ्गीकुर्वन्ति खलु, तदनुगुणत्वेन रूपेण अर्थानुसन्धानं कुर्वन्तु इति चेत् एते योगतन्त्रिणः तन्त्रे विद्यमानाः अपि ये वर्तन्ते तेपि ईश्वरम् अङ्गीकुर्वन्ति, परन्तु ईश्वरं केवलं निमित्तकारणं वदन्ति। उपादानकारणं किमिति चेत् प्रकृतिः इति वदन्ति। यथा नैयायिकाः प्रकृतिकारणत्वम् उपपादयन्ति, उपादानकारणत्वम् अवयवानाम्, ईश्वरस्य केवलं निमित्तकारणत्वं वदन्ति, तद्वदेव एते वदन्ति। परन्तु मन्वादिस्मृतिषु परमपुरुषस्य परब्रह्मतत्त्वस्यैव वेदान्तोदितरीत्या जगत्कारणत्वम् उपपादयन्ति। नाम ब्रह्मैव जगदुपादानकारणं, ब्रह्मैव जगन्निमित्तकारणम् इत्येतद् अङ्गीकुर्वन्ति। के? मनुस्मृतौ मन्वादयः, मनुः, याज्ञवल्क्यः, गौतमः इत्यादयः। अतः तदनुगुणत्वेन रूपेणैव उपब्रह्मणं वेदान्तार्थविस्तारः कार्यः। अतः स्पष्टयति योगस्मृत्यनुगुणत्वेन रूपेण वक्तुं शक्यते खलु प्रधानोपादानम् इति चेत् राद्धान्तस्तु कपिल एतेन योगः प्रत्युक्तः कपिलस्मृतिवत् योगः योगस्मृतिः अपि अनादरणीयैव। कुतः? वेदविरुद्धत्वाविशेषात्। यथा कपिलस्मृतौ वेदविरुद्धत्वं वर्तते तथैव योगस्मृतावपि वेदविरुद्धत्वमेव। वेदविरुद्धत्वे उभौ अपि समानौ। कस्मिन् समानौ? प्रकृतिकारणत्ववादे समानौ इत्यर्थः। हिरण्यगर्भस्यापि क्षेत्रज्ञत्वेन हिरण्यगर्भः अपि एकः जीवः एव। यद्यपि हिरण्यगर्भेण योगशास्त्रं प्रवर्तितं, परन्तु हिरण्यगर्भेण प्रवर्तितमिति कृत्वा प्रकृतिकारणवादं तु वयम् अङ्गीकर्तुं शक्नुमः वा? न शक्नुमः। अतः हिरण्यगर्भोऽपि क्षेत्रज्ञः एव। यथा कपिलः तथा एषोऽपि क्षेत्रज्ञः जीव एव। जीवानां तु भ्रान्तिः भवितुमर्हत्येव। यथा कपिलः भ्रान्तिमूलको भूत्वा प्रकृतिकारणत्वम् उपापादयत्, तथा हिरण्यगर्भः अपि भ्रान्तिमूलको भूत्वा प्रकृतिकारणत्वम् प्रकृतिकारणत्वमेव
उपपादनमकरोत् यद्यपि ईश्वरम् अङ्गीकरोति केवलं निमित्तकारणत्वेन रूपेण इव उपपादयति कुलालवत्। अतः योगस्मृतेः अपि भ्रान्तिमूलकत्वमेव योगस्मृत्यनुगुणत्वेन रूपेणापि वेदान्तविस्तारः कर्तुं वेदान्तार्थविस्तारः कर्तुं शक्य एव न। अतः एतेन योगः प्रत्युक्तः इति योगप्रत्युक्त्यधिकरणं। श्रीमते रामानुजाय नमः।